प्राणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम् आपदापहरणकालं सतां सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् मनोजवमार्षतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूरमुख्यं श्रीरामदूतं सरसा नमामि श्रीराघवं तत्तदात्मजमप्रमेयं श्रीरामपदं रघुकुलामय रत्नदीपम् नान्यस्पन्था विद्यते जनाय प्रजापतिस्तरदिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असङ्गते ह्रीष्यते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे। ओम गणानां गणपतिं नमामहिं गविं कवीनामुपवस्त्रवस्त्रपं ज्येष्ठराजं ब्रह्मणस्पदः नस्पण्मन्नोदभिसैदसादनं महागणाधिपतये नमः। ओम संचमे मयच मे प्रियंच मे न कामच मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे यन्ताच मे दत्ताच मे क्षेमच्च मे धृतच्च मे विस्पञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रचोच्च मे चीरञ्च मे लयच्च प्रतञ्च मे भृतञ्च मे यक्ष्मञ्च मे नामयच्च मे देवासश्च मे दीर्घायुष्मञ्च मे नमित्रञ्च मे भयञ्च मे शुभञ्च मे शैरञ्च मे शोषाच मे सुधिरञ्च मे। ओम शांति शांति शांति। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यमकुतो दैशभे नमः। नमस्ते हस्तधन्वने बाहुभ्यां तदे नमः। यातकिषुपदमासुभं बभोपदेतनहं शिवाश्रव्या यातपदया नो रुद्रमृणयां याते रुद्रशिवातनोरघोरापापकासनीं दयान् हस्तनवासन्तमया गिरिखन्तापि चाकसेः यामि शृङ्गिरिखन्तहस्तेऽपि वर्षस्तभे शिवाङ्गिरिददाङ्गुरमाधिकं शैपुरुषं जगतम् स्वेन वचसा गिरिसाक्षावधांसें यदाह सर्वमित्यगतयक्ष्मकं सुमनाहतम् मध्यवोचतधिभक्ता प्रथमो दैव्योऽभिषेकम् अहेपुत्स सर्वाञ्जम्पयन् सर्वात्वयातदान्यः असविः साम्रो अरुणपतपब्रुसुमङ्गलः ये चैमागं रुद्रा अभितो चक्षुश्रिता सहस्रसो वैशाखं मेडयेमहे असवयो असर्पजनीरग्रीवाभिलोहितः उदैनं गोपाहतु सन्नतृसन्नदार्जः उदैनं विश्वाभूतानिन्दतुष्कारुणयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेदुषे